ം സച്ചിദാനന്ദരൂപം ലുണ്ഡലം ഗോകുലേ വ്രജമാനം യശോദഭിയോ ലോകമാനം പാരമൃഷ്ടമോധൃത്യഗോപ്യ രുദന്തം മുഹുർനേത്രയുഗ്മം മൃജന്തം कराम् भोजयुग्मेन सातङ्गनेत्रं मुहुः स्वासकम्बात्रिरघाङ्गकण्ठ स्थितग्रैवं दामोदरं भक्तिबद्धम् इति दृक्स्वलीलाभिर् स्वघोषं निमज्जन्तम् आख्यापयन्तम् त्वदीयेषिदाज्ञेषु भक्तैर्जितत्वं पुनः प्रेमतस्तं शतावृत्तिवन्दे वरं देवमोक्षं न मोक्षावधिं वा न चान्यं वृणेहं वारेषादपिहा इदं ते वा गोपालबालम् सादा मे मनस्या वीरास्तम किमन्ने इदम ते मुखाम् बोझं अत्यन्द कुंडले वृद्धं कुण्डले स्निग्ध रक्तैश्च गोप्या मुहो चुम्बिदं बिम्ब रक्ताधरं मे मनस्या विरास्ता मलम लक्षलाभे नमो देव दामोदरनन्दविष्णो प्रसीदप्रभो दुःखजलाब्धिमग्नं कृपादृष्टिवृष्ट्यादिनं दी बधानु गृहाणे क्षमामग्न मेधाक्षिदृश्या कुबेरात्मजौ बद्धमृतैव यद्वद् त्वया मोचितौ भक्तिभाजौ कृतौ च तथा प्रेमभक्तिं स्वकामे प्रयच्छ न मोक्षे गृहो मेऽस्ति दामोदरेहं नमस्ते स्तु धाम्ने धाम्नि नमो राधिकायै त्वदीयप्रियायै नमो अनन्दलीलाय देवाय तुभ्यं नमो राधिकायै त्वदीयप्रियायै नमो अनन्द लीलाय तुभ्यम्